सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं स्वाहा। सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा। निवृत्तास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिविरूपाश्रितं स्वाहा। चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रिया सुशोभितोरस्कं रत्नकेयूरमुद्रितं स्वाहा। काञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा। विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वाहा। कमलसंवासं कृत्वा कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः स्वाहा। सर्वगोपिस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा। मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः स्वाहा। सर्वविद्याधिपः पातु नृसिंहो रसना मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः स्वाहा। पातु मे कण्ठं स्कन्धौ भूधरान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा। करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः स्वाहा। पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु बृहरिः स्वनाभि ब्रह्मसंस्तुतः स्वाहा। ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् स्वाहा। मनोभवः पातु जानुनीनररूपधृक् जङ्घे पातु धराभारहर्ता योऽसौर्यकेसरी स्वाहा। सुरराज्यप्रदः पातु पादौ मे बृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुं स्वाहा। पातु महावीराग्रजोपितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा। पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः स्वाहा। पातु भद्रो मे सर्वमङ्गलदायकः
यतः पातु मृत्योर्मृत्युर्मृकेसरी स्वाहा गच्छन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् गच्छन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् स्वाहा दीप्यन्तम् तापयन्तम् दिवि दिग्विजम् क्षेपयन्तम् क्षिपन्तम् दीप्यन्तम् तापयन्तम् दिवि दिग्विजम् क्षेपयन्तम् क्षिपन्तम् स्वाहा क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् स्वाहा वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि स्वाहा